भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः प्रवर्तिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतसंवने च नमो गिरिजाय च शिपिभिष्टाय च नमो मेधुष्टमाय च शुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयते च नमो वृद्धाय च संवर्धने च नमो अग्र्याय च प्रथमाय च नम आशवे चाजिराय च नमस्येभ्रियाय च शीभ्याय च नम ओन्याय चावस्वन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुद्धियाय च नमः श्रोभ्याय च प्रतिसर्याय